श्रीपरमात्मने नमः अध अष्टमोऽध्यायः अर्जुन उवाच किम् तद्ब्रह्म किमध्यात्मम् किम् कर्म पुरुषोत्तम अधिभूतम् च किम् प्रोक्तम् अधिदैवम् किमुच्यते यज्ञः कथम् कोऽत्र देहेऽस्मिन्मरुसूदन प्रयाणकाले च कथम् ज्ञेयोऽसि नियतात्मभिः श्रीभगवारुवाच अक्षरम् ब्रह्म परमम् स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरो विसर्गकर्मसौज्ञतः अधिभूतम् क्षरो भावः पुरुषश्चाधिदैवतम् अहियज्ञोऽहमेवात्र देहे देहभृतां वर अन्तकाले च मामेव स्मरन्मुक्त्वा कलेवरम् यः प्रयाति समद्भावम् याति नास्त्यत्र संशयः यम् यम् स्मरन् भावम् कलेवरम् तम् तमेवैदिकौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु युध्य च मय्यर्पितमनोबुद्धिर्मा मे वैश्यस्य संशयम् अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमम् पुरुषम् दिव्यम् याति पार्थानुचिन्तयन् रविम् पुराणम् मनुषासुधारम् आणोरणीयाम् समनुस्मरेद्यः सर्वस्य धातारमचिन्त्यरूपम् आदित्यवर्णम् तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्यायुक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सतम् परम् पुरुषमुपैति दिव्यम् यदक्षरम् वेदविदो वदन्ति विशन्ति यद्यतयो वीतरागाः यदिच्छन्तो ब्रह्मचर्यम् चरन्ति तत्ते पदम् सङ्ग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोरुधिरुध्य च मूर्ध्धायात्मनः प्राणम् आस्थितो योगधारणा आक्षरं विद्ये अक्षरम् ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन्तेऽहम् स याति परमाम् गतिम् अनन्यचेता सततम् यो माम् स्मरति नित्यशः तस्याहम् सुलभः पार्थनित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतम् नाप्नुवन्ति महात्मानः संसिद्धिम् परमाम् गता ्रह्मभुवनाल्लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय न विद्यते सहस्रयुगपर्यन्तम् अहविहद्ब्रह्मणो विदुः रात्रिम् युगसहस्रान्ताम् देहो रात्रविलोचना व्यक्तय सर्वा प्रभवन्त्य रात्र्यागमे रात्री आगमे प्रलीयन्ते तत्रैवा व्यक्तौ सौज्ञके भूतक्रामत् सेवायम भूत्वा भूत्वा प्रलीयते रात्री आगमे वशार्थ प्रभवत्य हरागमे परस्तस्मात्तु भावोऽन्यो व्यक्तो व्यक्तात् सनातनः यः स सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोऽक्षर इत्युक्तः समाहुः परमाम् गतिम् यम् प्राप्य न निवर्तन्ते तद्धामपरमम् मम पुरुषः स परपार्थ ्यस्तुनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदम् ततम् यत्र काले आवृत्तिम् चैव योगिनः प्रयाता यान्ति तम् कालम् वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्लक्षणमासुत्तरायणम् तत्र प्रयाता गच्छन्ति ब्रह्म ब्रह्मविदोजनाः धूमो रात्रिस्तथा कृष्णश्रणमासालक्षिणायनम् तत्र चान्द्रमसं ज्योतिर्योगी प्राप्यनिवर्तते शुक्लकृष्णे गतीये ते जगतः शाश्वते मते एकया यात्यनावृत्तिम् अन्यया वर्तते पुनः नैते स्मृति पार्थजानन् योगी मुयिरति कश्चन सर्वेषु कालेषु योगयुक्तो भवार्जुन एरेषु यज्ञेषु तपःसु चैव दानेषु यत् पुण्यफलम् प्रदिष्टम् तत्सर्वमिदम् विजित्वा योगीपरम् स्थानमुपैति चाद्यम् हरि ओम् दत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः श्री पुरुषार्पणमस्तु हरे नमः हरे नमः हरे नमः